श्रीमद्भागवतं षष्ठस्कन्धः अद तृतीयोऽध्यायः 20 श्लोकम्। स्वयंभू नारद शम्भु कुमारः कपिलो मनुः प्रह्लादो जनको भीष्मो बलिर्वैयाशगिर्वयम् 12 विजानीमो धर्मं भागवतं पठाः कुक्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतमश्नुते एतावानेव लोकेऽस्मिन् पुंसा धर्म परं स्मृतः भक्तियोगो भगवते तन्नामगृगनादिभिः नामोच्चारणमाहात्म्यं हरे पश्यदद्वुत्रकाः अजामिलोभियेनैव मृत्यो भाषादमुच्यत एतावदालामहनिर्हरणाय पुंसा सङ्कीर्तनं भगवतो गुणकर्म नाम्ना विकृष्य पुत्रमघवान् यत् अजामिलोऽपि नारायणेति म्रियमान इयाय मुक्तिं प्रायेण वेदददितं न महाजनोऽयं देव्या विमोहितमधिर्पद माययालं त्रय्यां जटीकृतमधिर्मधुपुष्पिताया वैदानिके महति कर्मणि युज्यमानः एवं विमृश्य सुतियो भगवद्यनन्ते सर्वात्मना विदधते खलु भावयोगं ते मेन दण्डमर्हन्यत यत्यमीषां स्याद्बाधकं तदपि हन्यूरुकाय पादः दे देव सिद्ध परिगीत पवित्रगाथा येषादवः समदृशो भगवत्प्रपन्नाः धानो वशीतत हरे कथयाभिगुप्तान् नैषां वयं न च वय प्रभवाम दण्डे धानानयद्वमशतो विमुखान् मुकुन्द पादारविन्दमहरन्दरसादजश्रं निष्कञ्जनै परमहंसकुलैरसज्ञै जुष्टागृकेन रव्यवर्त्मनि वत्तदृष्णान् जिह्वाण भक्ति भगवद्गुणनामधेयं शेदच्चन स्मरति तच्चरणारविन्दं कृष्णाय नो नमति यच्चर एकताभि धानानयद्वम सदो अकृत विष्णुकृत्यान् तं क्षम्यतां स भगवान् पुरुषः पुराणो नारायण स्वपुरुषैर्यदसत्कृतं नः स्वानामगुणविदुषां रचिताञ्जलीनां क्षान्तिकरीयसि नमः पुरुषाय भूम्ने तस्मात् सङ्कीर्तनं विष्णोः जगन्मङ्गलमंहसां महतामपि गौरव्य विद्यैकान्तिकनिष्कृतं शृण्वतां गृणतां वीर्यान् उत्तमानि हरेर्मुहुः यदा सुजायता भक्त्या शुद्ध्येनात्मा विरददादिभिः कृष्णाङ्घ्रिपद्ममधुलिन्न पुनर्विष्टश्च माया गुणेश रमते वृजिनापकेशो अन्यस्तु कामगत आत्मरज प्रमाष्टो मीहेद कर्म यत एव रजः पुनः स्यात् इत्थं सभद्रो कथितं भगवन्महित्वं संसृत्य विस्मरति यो यमकिङ्करास्ते नैवाचदाश्रय जयनं प्रतिसङ्गमाना द्रष्टुं च बिभ्यति ततः प्रभृति स्वराजन् इतिहासमिमं कुक्यं भगवान् कुम्भसम्भवः कथयामास मलय आशीनो हरिमर्चयन् इति श्रीमद्भागवतमहापुराणे षष्ठस्कन्धे यमपुरुषसंवादे तृतीयोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।